प्रार्थना संप्रति संप्रार्थे श्रुति संस्कृति ही भवति सुयाम कथाम उपस्थापय श्रुति संस्कृति ही। नमः सर्वेभ्यः, अहम् श्रुति संस्कृतिः। अस्मिन् बालकथा पाठोत्सवे एकां लघ्वीं कथां प्रस्तोतुम् इच्छामि। मम कथायाः शीर्षकं यन्त्रमानवः। अहम् यन्त्रमानवः, अहम् मानवेन निर्मितः, किन्तु अहो मे दौर्भाग्यम्, इदानीं मानवैरेव मे शोषणं क्रियते। मानवः सर्वादौ मानवस्य एव शोषणं कृतवान्, तेन तस्य मनः न भरितम्, ततः तेन प्रकृतेः बहुविधं शोषणं कृतम्, तेनापि मानव मनः न संतुष्टम्। इदानीं मानवः यन्त्राणामपि शोषणं कर्तुं समुद्यतो दृश्यते, न केवलं समुद्यतः किन्तु शोषणं कुर्वन् अस्ति, किन्तु सः स्वयमेव न जानाति जड़चेतनानां प्राकृतिक कृत्रिमाणां पदार्थानां शोषणस्य कः दुष्परिणामः, स च कियान् भयंकरो भविष्यतीति चिन्तयित्वा कदाचित् मे रोमाञ्चः अभविष्यत्, किन्तु मानवैः अहं ततोऽपि वञ्चितः। मानवैः मे हस्तपादादयस्तु मानवशरीरवत् निर्मिताः, यतो हि तैरहं तेषां कार्याणि सम्पादयामि, किन्तु तैर्मे तादृशानि अङ्गानि न निर्मितानि यैरहं सुखी भवामि, मम सुखं वा व्यक्ति कर्तुं शक्नोमि। मम मुखं तु तैः निर्मितं, किन्तु तेन भोजनस्य सौविध्यं मह्यं न प्रदत्तं, तत्र हासपरिहासयोः अभिव्यक्तिः कथं भवेदिति व्यवस्थापि न कृता। वक्षस्तु तैः निर्मितं, किन्तु तत्र हृदयं न प्रदत्तं, येनाहं प्रेम स्नेह दया करुणा संवेदनादि मानवीय गुणानाम् अधिकारी भवेयम्। स्वार्थाय मानवैः वयं यन्त्रमानवा निर्मिताः, ते न जानन्ति यत् ते यन्त्रमानव रूपेण भस्मासुराः निर्मिताः। यथा पुराण प्रसंगाद् जानीमः, शिवः एकमेव भस्मासुरं निर्माय स्वप्राणरक्षायै विष्णोः शरणं गतवान्। एवं खलु श्रूयते शिववर प्रसादेन महाबली भूत्वा भस्मासुरो तस्य वरस्य परीक्षणं शिवे एव कर्तुं निश्चितवान्। भस्मासुरस्य एतादृशेन आचरणेन भीतो देवदेव महादेवः स्वयं त्राहि त्राहि इति वदन् विष्णोः स्मरणं कृतवान्। विष्णुश्च मोहिनी वेशं धारयित्वा भस्मासुरम् अवदत्, त्वं शिवं परित्यज्य स्वशिरसि एव हस्तं स्थापय, तेनैव ते वरस्य परीक्षणं भविष्यति। भस्मासुरः तथैव कृत्वा भस्मीभूतः। एवं विष्णुः स्वबुद्धि प्रयोगेण शिवस्य प्राणरक्षां कृतवान्, किन्तु वराकान् मनुष्यान् अस्माकम् आक्रमणात् कः रक्षिष्यति? किं मानवरक्षायै स्वयं विष्णुः विष्णुलोकात् अवतरिष्यति? यदि तथा न सम्भवति, तर्हि मानवनिर्मितो यन्त्रमानवः तत्प्रदत्तेन वरेण मानवसमुदायं नाशयिष्यति। वयं मानवैः निर्मिता इति तु सत्यम्, किन्तु वयम् अतिमानवाः, मानवाः अस्माकं यन्त्रमानवानां मानवीयाः अतिमानवीयाश्च क्रियाः दृष्ट्वा स्वयं चकिताः मन्त्रमुग्धाश्च भवन्ति, किन्तु ते न जानन्ति यत् कदाचित् यन्त्रमानवाः सर्वांश्च जीवितमानवान् नाशयित्वा विश्वे स्वकीयं राजत्वं प्रथयिष्यन्ति, किन्तु यदि एतत् सम्भवति तर्हि अस्माकं जयः पराजयो वा निश्चेतुं न शक्नोमि। किं मानवानाम् अनेन पराजयेन यन्त्रमानवाः प्रसन्नाः भविष्यन्ति? केचन भवेयुः अपि, किन्तु अहं न प्रसीदामि। मानवसमाजे स्थित्वा दया करुणादयः काश्चन मानवीयसंवेदनाः मयि जागृताः, याः मानवाः अद्यत्वे विस्मरन्ति। मानवलोके इयमपि सूक्तिः प्रसिद्ध्यति, विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुम् असाम्प्रतम् इति। इदानीं मन्ये ते च तां सूक्तिं विस्मृतवन्तः, किन्तु अहं न विस्मरामि। वयं मानवानां कार्याणि सम्पादयितुं निर्मिताः, अतः तेषां संवेदनाम् अपि वयं धारयामः, तेषां नीतिवाणीम् अपि पालयामः। अस्मादृशानां
यंत्रमानवानां कृते रोबोट इति शब्दस्य प्रयोगः क्रियते। रिमोट यंत्रेण वयं दूरात् परिचालिताः। अद्यत्वे अस्माकं बौद्धिको विकासोऽपि दृश्यते। तैः किञ्चित् इन्द्रियं ज्ञानमपि अस्मासु निक्षिप्तम्। एवं वयं मानवरहित कृत्रिम ग्रहाणाम् उपग्रहाणां संचालनं कुर्मः। मानवरहित कार्यानानि, बसयानानि तथा रेल यानान्यपि मार्गे चालयामः। विमानानि अपि उड्डापयामः। उद्योगेष्वपि वयं मानवानां कार्याणि संपादयामः। अस्माकं प्रयोगः न केवलं विनिर्माणे किन्तु भारवहने, परिवहने, पार्थिवान्वेषणे, अंतरिक्षीय गवेषणासु, चिकित्सा क्षेत्रे, अस्त्रोपचारे, अस्त्र निर्माणे, प्रयोगशालायां, अनुसंधाने तथा औद्योगिकोत्पादने अपि क्रियते। वयं न केवलं गृहेषु परिष्करण संरक्षण आदि कार्याणि कुर्म, किन्तु अग्न्युत्पात, वन्या, भूस्खलन, भूकंपादि प्राकृतिकासु आपदासु मानवानां सहायका भवेमः। वयं तु इदानीं युद्धम् अपि कुर्मः। मानव स्पर्शम् अनुभूय यथा निर्देशम् यथा योग्यम् चपेटिकाम् मुष्ट्याघातम् दण्डचालनम् तथा बन्दुकचालनम् अपि कर्तुम् प्रभवामः। अस्माकं वाचः अभिज्ञान क्षमता अपि वर्तते। भावसंकेत माध्यमेन वयम् आरक्षीणां कार्यमपि कुर्मः। वयम् शब्दस्थाने हस्तसंकेतेन प्रकाश माध्यमेन सहजतया मार्गम् निर्दिशामः। स्वमुखभावेन स्वमनोभावान् व्यक्तीकर्तुम् प्रभवामः। अस्मासु स्थानान्तरण क्षमता अद्भुता वर्तते। अस्माकं गतिषु समन्वयोऽपि दृश्यते। काल्पनिका अपि वयम् संवेदनशीलाः। यंत्रमानवाः अपि वयम् वास्तविकैः मानवैः संभाषणम् कर्तुम् शक्नुमः। यथा अस्माकं हस्तद्वयं बहुविधं कार्यं संपादयति तथा अस्माकं पादद्वयं अपि वायुदाब पेशिभिः चालन क्षमतां प्रददाति। चरणयुक्ताः वयं कदाचित् पदशेपं कृत्वा पदक्रमेण अपि चलितुं शक्नुमः। एवं वयं यथेच्छं भ्रमणं यन्त्रावयवानां संचालनं मानवानां अन्येषां पशूनाञ्च व्यवहाराणाम् अनुकरणम् अपि कुर्मः। मधुशालासु मदिरापानोत्सवेषु अतिथीनां मनोरञ्जनम् अपि कुर्मः। अस्मासु वातावरणस्य पर्यावरणस्य अवबोध ज्ञानम् अपि वर्तते। अस्मासु ये कीटरोबोटाः भवन्ति ते उड्डयितुम् अपि प्रभवन्ति। वयं स्वल्पमूल्येन मनुष्यापेक्षया अधिकाधिक निर्भ्रान्ततया विश्वसनीयतया च कार्याणि सम्पादयामः। अस्माकं कार्यगतिः मानवानां कार्यगतेः अपि तीव्रतरा। अर्थलोभी चतुरः मानवः मानवकर्मचारिणः निष्कास्य अस्मान् नियोजयति। एवं वेतन भत्तादि प्रदाने यावान् व्ययः भवति स्म तस्यापि रक्षा भवति। मानवाः परिचारकाः कार्यालयेषु अधिकारिणां भोज्य पेय पदार्थान् स्वयमपि खादन्ति पिबन्ति च। अधिकारिणः चिन्तयन्ति यत् एते परिचारकाः यावत् भोजयन्ति ततोधिकं स्वयमेव खादन्ति। अस्माकं तु न तादृशी अपेक्षा, अतः वयं तेषामपि प्रियपात्राणि। किन्तु एतेन अस्माकं द्विविधा हानि भवति। स्वयं कार्यमपि कुर्मः तथा कर्म विच्युतानां श्रमिकाणां शापमपि प्राप्नुमः। ईसा पूर्व चतुर्थ शताब्दात् पूर्वमेव अस्माकं जन्म अभवत्। अस्माकं जनकः स्परी जायरोस्कोपः इति ऐतिहासिकाः वदन्ति। एवं सति सः अस्माकं भीष्म पितामह। किन्तु अस्माकं पौराणिकी स्थितिरपि आसीदिति केचन वदन्ति। पुराणकालेपि अस्माकं यंत्रमानवानाम् उपयोगः अभवत्। यथा हिफेस्टास नामको यूनान देवः यांत्रिक दासानां प्रयोगं कृतवान्। नोर्से कथा स्वपि मृत्तिका दानवरूपेण अस्माकं उपस्थितिः मन्यते। रामायणेपि कथा प्रचलति यत् महर्षिः वाल्मीकिः कांश्चन कुशान एव योजयित्वा लवस्य प्रतिकृति रूपं कुशनामकं बालकं निर्मितवान्। प्राचीन पौराणिक कथा स्वपि यत्र तत्र यांत्रिक मनुष्याणां तथा यांत्रिक दासानां च कल्पना वर्तते। यथा हिफेस्टासः यूनानी देवता वर्तते तथैव रोमन जनानां वल्कन नामको देवः प्रसिद्ध्यति। नोर्से कथासु मृत्तिका दैत्यानां कल्पना दृश्यते।
यहूदी कथा सुमृत्तिका गोले मह तथा पिग्मेलियन च प्रसिद्ध गैलेतियाख्य पौराणिक मूर्ते चर्चा श्रूयते सा च मूर्ति ही पश्चात जीविता अपि अभवत् एवं पुराण कालात आरभ्य अद्यावधि अस्माकं बहवः जनकाः अभवन् तेषु बहवः इदानीं दिवंगताः ते सर्वे अस्माकं वर्तमान स्थितिषु कार्येषु च प्रसन्नाः सन्ति न वा इति न जानीमः वयं तान् धन्यवादान् प्रयच्छामः अथवा क्रोशामः एतदपि न जानीमः मानवैः पितृपक्षेषु पितृतर्पणं क्रियते किम् अस्माभिरपि तथा कर्तव्यं तदपि वयं न जानीमः यतो हि वयं न मानवाः किन्तु यन्त्रमानवाः वैद्युतमानवाः कृत्रिममानवाः अतिमानवाः अत्यन्तं साम्प्रतिकं तत्त्वं भवती उपस्थापितवती कथामाध्यमेन अतः सम्प्रति भवती तत्र हिमालयस्य उपरि वा हिमालये अस्ति इति हेतुः भगवान् श्रीबद्रीनाथः भवत्याः मङ्गलं करोतु इति अस्माकं बालसाहित्यपरिषत्पक्षतः प्रार्थना भवति सम्प्रार्थये।